श्री गणेशाय नमः। अथ श्री नारायण हृदय स्तोत्र। ओम अस्य श्री नारायण हृदय स्तोत्र महामन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः। नारायणो देवता नारायण प्रीत्यर्थे जपे विनियोगः। ओम नारायणः परं ज्योतिः आत्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोस्तुते। नारायणः परो देवो धाता नारायणः परः नारायणः परो धाता नारायण नमोस्तुते। नारायणः परं धाम ध्यानं नारायणः परः नारायण परो धर्मो नारायण नमोस्तुते। नारायणः परो देवो विद्या नारायणः परः विश्वं नारायणः साक्षान् नारायण नमोस्तुते। नारायणाद् विधिर्जातो जातो नारायणाद् भवः जातो नारायणादिन्द्रो नारायण नमोस्तुते। रविर्नारायणस्तेजः चन्द्रो नारायणो महः वह्निर्नारायणः साक्षात् नारायण नमोस्तुते। नारायण उपास्यः स्यात् गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोस्तुते। नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखम् हरिर्नारायणः शुद्धिर्नारायण नमोस्तुते। निगमावेदितानन्त कल्याणगुणवारिधे नारायण नमस्तेस्तु नरकारणवतारक जन्म मृत्युजरा व्याधि पारतन्त्र्यादिभिः सदा दोषैरस्पृष्टरूपाय नारायण नमोस्तुते। वेदशास्त्रार्थविज्ञान साध्यभक्तेकगोचर नारायण नमस्तेस्तु मामुद्धर भवार्णवात् नित्यानन्दमहोदार परात्पर जगत्पते। नारायण नमस्तेस्तु मोक्षसाम्राज्यदायिने आब्रह्मस्तम्भपर्यन्तम् अखिलात्ममहाश्रय सर्वभूतात्मभूतात्मन् नारायण नमोस्तुते। पालिताशेषलोकाय पुण्यश्रवणकीर्तन नारायण नमस्तेस्तु प्रलयोदकशायिने निरस्तसर्वदोषाय भक्त्यादिगुणदायिने नारायण नमस्तेस्तु त्वां विना नहि मे गतिः। धर्मार्थकाममोक्षाख्य पुरुषार्थप्रदायिने नारायण नमस्तेस्तु पुनस्तेस्तु नमो नमः। नारायण त्वमेवासि दहराख्ये हृदि स्थितः प्रेरिता प्रेर्यमाणानां त्वया प्रेरितमानसः त्वदाज्ञां शिरसा कृत्वा भजामि जनपावनां नानोपासनमार्गाणां भवकृद्भावबोधकः भावार्थकृद्भवातीतो भवसौख्यप्रदो मम। त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं त्वदधिष्ठानमात्रेण सा वै सर्वार्थकारिणी। त्वमेव तां पुरस्कृत्य मम कामान् समर्थय न मे त्वदन्यस्त्रातास्ति त्वदन्यं न हि दैवतं त्वदन्यं न हि जानामि पालकं पुण्यवर्धनं। यावत् सांसारिको भावो मनस्थो भावनात्मकः तावत् सिद्धिर्भवेत् साध्या सर्वदा सर्वदा विभो। पापिनामहमेकाग्रो दयालूनां त्वमग्रणीः दयनीयो मदन्योऽस्ति तव कोत्र जगत्त्रये। त्वयाहं नैव सृष्टश्चेत्
न स्यात्तव दयालुता आमयो वा न सृष्टश्चित् औषधस्य वृथोदयः पापसङ्गपरिश्रान्तः पापात्मा पापरूपधृक् त्वदन्यः कोऽत्र पापेभ्यः त्रातास्ति जगतीतले त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देवदेव प्रार्थनादशकं चैव मूलाष्टकमतः परं यः पठेत् शृणुयान्नित्यं तस्य लक्ष्मीः स्थिरा भवेत् नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं यदि चैतद्विना कृतं तत्सर्वं निष्फलं प्रोक्तं लक्ष्मीः क्रुध्यति सर्वदा एतत् संकलितं स्तोत्रं सर्वाभीष्टफलप्रदं जपेत् संकलितं कृत्वा सर्वाभीष्टमवाप्नुयात् नारायणस्य हृदयम् आदौ जप्त्वा ततः परं लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणं पुनः पुनर्नारायणं जप्त्वा पुनर्लक्ष्मीनुतिं जपेत् तद्वद्धोमादिकं कुर्यात् एतत् संकलितं शुभम् एवं मध्ये द्विवारेण जपेत् संकलितं शुभम् लक्ष्मीहृदयके स्तोत्रे सर्वमन्यत् प्रकाशितं सर्वान् कामान् वाप्नोति आधिव्याधिभयं हरेत् गोप्यमेतत् सदा कुर्यात् न सर्वत्र प्रकाशयेत् इति गुह्यतमं शास्त्रं प्रोक्तं ब्रह्मादिभिः पुरा लक्ष्मीहृदयप्रोक्तेन विधिना साधयेत् सुधिः तस्मात् सर्वप्रयत्नेन साधयेत् गोपयेत् सुधिः यत्रैतत् पुस्तकं तिष्ठेत् लक्ष्मीनारायणात्मकं भूतपैशाचवेताल भयं नैव तु सर्वदा भृगुवारे तथा रात्रौ पूजयेत् पुस्तकद्वयं सर्वदा सर्वदा स्तुत्यं गोपयेत् साधयेत् सुधिः गोपनात् साधनान् लोके धन्यो भवति तत्त्वतः। अथ श्री हरि स्तोत्रम्। गोविन्दं गोकुलानन्दं गोपालं गोपीवल्लभं गोवर्धनोद्धरं धीरं तं वन्दे गोमतीप्रियं नारायणं निराकारं नरवीरं नरोत्तमं नृसिंहं नागनाथं च तं वन्दे नरकान्तकं पीताम्बरं पद्मनाभं पद्माक्षं पुरुषोत्तमं पवित्रं परमानन्दं तं वन्दे परमेश्वरं राघवं रामचन्द्रं च रावणारिं रमापतिं राजीवलोचनं रामं तं वन्दे रघुनन्दनं वामनं विश्वरूपं च वासुदेवं च विठ्ठलं विश्वेश्वरं विभुं व्यासं तं वन्दे वेदवल्लभं दामोदरं दिव्यसिंहं दयालुं दीननायकं दैत्यारिं देवदेवेशं तं वन्दे देवकीसुतं मुरारिं माधवं मत्स्यं मुकुन्दं मुष्टिमर्दनं मुञ्जकेशं महाबाहुं तं वन्दे मधुसूदनं केशवं कमलाकान्तं कामेशं कौस्तुभप्रियं कौमोदकीधरं कृष्णं तं वन्दे कौरवान्तकं भूधरं भुवनानन्दं भूतेशं भूतनायकं भावनैकं भुजङ्गेशं तं वन्दे भवनाशनं जनार्दनं जगन्नाथं जगज्जाड्यविनाशकं जमदग्निं परं ज्योतिस् तं वन्दे जलशायिनं
चतुर्भुजं चिदानन्दं मल्लचाणूरमर्दनं चराचरगुरुं देवं तं वन्दे चक्रपाणिनां श्रियःकरं श्रियोनाथं श्रीधरं श्रीवरप्रदां श्रीवत्सलधरं सौम्यं तं वन्दे श्रीसुरेश्वरं योगीश्वरं यज्ञपतिं यशोदानन्ददायकं यमुनाजलकल्लोलं तं वन्दे यदुनायकं शालिग्रामशिलाशुद्धं शङ्खचक्रोपशोभितं सुरासुरैः सदा सेव्यं तं वन्दे साधुवल्लभं त्रिविक्रमं तपोमूर्तिं त्रिविधघौघनाशनं त्रिस्थलं तीर्थराजेन्द्रं तं वन्दे तुलसीप्रियम् अनन्तमादिपुरुषम् अच्युतं च वरप्रदम् आनन्दं च सदानन्दं तं वन्दे चाघनाशनं लीलया धृतभूभारं लोकसत्त्वैकवन्दितं लोकेश्वरं च श्रीकान्तं तं वन्दे लक्ष्मणप्रियं हरिं च हरिणाक्षं च हरिनाथं हरप्रियं हलायुधसहायं च तं वन्दे हनुमत्पतिं हरिनामकृता माला पवित्रा पापनाशिनी बलिराजेन्द्रेण चोक्ता कण्ठे धार्या प्रयत्नतः। अथ श्री तुलसी स्तोत्रम्। जगद्धात्री नमस्तुभ्यं विष्णोश्च प्रियवल्लभे यतो ब्रह्मादयो देवाः सृष्टिस्थित्यन्तकारिणः नमस्तुलसी कल्याणी नमो विष्णुप्रिये शुभे नमो मोक्षप्रदे देवी नमः सम्पत्प्रदायिके तुलसी पातु मां नित्यं सर्वापद्भ्योऽपि सर्वदा कीर्तितापि स्मृता वापि पवित्रयति मानवं नमामि शिरसा देवीं तुलसीं विलसत्तनुं यां दृष्ट्वा पापिनो मर्त्या मुच्यन्ते सर्वकिल्बिषात् तुलस्या रक्षितं सर्वं जगदेतच्चराचरं या विनिहन्ति पापानि दृष्ट्वा वा पापिभिर्नरैः नमस्तुलस्यतितरां यस्यै बद्धाञ्जलिं कलौ कलयन्ति सुखं सर्वं स्त्रियो वैश्यास्तथा परे तुलस्या नापरं किञ्चित् दैवतं जगतीतले यथा पवित्रितो लोको विष्णुसङ्गेन वैष्णवः तुलस्याः पल्लवं विष्णोः शिरस्यारोपितं कलौ आरोपयति सर्वाणि श्रेयांसि वरमस्तके तुलस्यां सकला देवा वसन्ति सततं यतः अतस्तामर्चयेल्लोके सर्वान् देवान् समर्चयन् नमस्तुलसी सर्वज्ञे पुरुषोत्तमवल्लभे पाहि मां सर्वपापेभ्यः सर्वसम्पत्प्रदायिके इति स्तोत्रं पुरा गीतं पुण्डरीकेण धीमता विष्णुमर्चयता नित्यं शोभनैस्तुलसीदलैः तुलसी श्रीर्महालक्ष्मीर्विद्या विद्यायशस्विनी धर्म्या धर्मानना देवी देवी देवमनःप्रिया लक्ष्मी प्रियसखी देवी द्यौर्भूमिरचलाचला षोडशैतानि नामानि तुलस्याः कीर्तयन्नरः लभते सुतरां भक्तिम् अन्ते विष्णुपदं लभेत् तुलसी भूर्महालक्ष्मीः पद्मिनी श्रीर्हरिप्रिया तुलसी श्रीसखीशुभे पापहारिणि पुण्यदे नमस्ते नारदनुते नारायण मनःप्रिये। अथ श्री शालिग्राम स्तोत्रम्। अस्य श्री शालिग्राम स्तोत्रमन्त्रस्य
श्रीभगवान् ऋषिः श्रीनारायणो देवता अनुष्टुप् छन्दः श्रीशालिग्राम स्तोत्रमन्त्र जपे विनियोगः। युधिष्ठिर उवाच श्रीदेवदेव देवेश देवतार्चनमुत्तमं तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तम। श्रीभगवानुवाच गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे दशयोजनविस्तीर्णा महाक्षेत्रवसुन्धरा शालिग्रामो भवेद्देवो देवी द्वारावती भवेत् उभयोः सङ्गमो यत्र मुक्तिस्तत्र न संशयः। शालिग्रामशिला यत्र यत्र द्वारावती शिला उभयोः सङ्गमो यत्र मुक्तिस्तत्र न संशयः। आजन्मकृतपापानां प्रायश्चित्तं य इच्छति शालिग्रामशिलावारि पापहारि नमोऽस्तु ते। अकालमृत्युहरणं सर्वव्याधिविनाशनं विष्णोः पादोदकं पीत्वा शिरसा धारयाम्यहम्। शङ्खमध्ये स्थितं तोयं भ्रामितं केशवोपरि अङ्गलग्नं मनुष्याणां ब्रह्महत्यादिकं दहेत्। स्नानोदकं पिबेन्नित्यं चक्राङ्कितशिलोद्भवं प्रक्षाल्य शुद्धं तत्तोयं ब्रह्महत्यां व्यपोहति। अग्निष्टोमसहस्राणि वाजपेयशतानि च सम्यक् फलमवाप्नोति विष्णोर्नैवेद्यभक्षणात्। नैवेद्ययुक्तां तुलसीं च मिश्रितां विशेषतः पादजलेन विष्णोः योष्णाति नित्यं पुरतो मुरारिः प्राप्नोति यज्ञायुतकोटिपुण्यं। खण्डिता स्फुटिता भिन्ना वह्निदग्धा तथैव च शालिग्रामशिला यत्र तत्र दोषो न विद्यते। न मन्त्रः पूजनं नैव न तीर्थं न च भावना न स्तुतिर्नोपचारश्च शालिग्रामशिलार्चने। ब्रह्महत्यादिकं पापं मनोवाक्कायसम्भवं शीघ्रं नश्यति तत्सर्वं शालिग्रामशिलार्चनात्। नानावर्णमयं चैव नानाभोगेन वेष्टितं तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम्। नारायणोद्भवो देवश्चक्रमध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम्। कृष्णे शिलातले यत्र सूक्ष्मं चक्रं च दृश्यते सौभाग्यं सन्ततिं धत्ते सर्वसौख्यं ददाति च। वासुदेवस्य चिह्नानि दृष्ट्वा पापैः प्रमुच्यते। श्रीधरः सुकरे वामे हरिद्वर्णस्तु दृश्यते। वराहरूपिणं देवं कूर्माङ्गैरपि चिह्नितं गोपदं तत्र दृश्येत वाराहं वामनं तथा। पीतवर्णं तु देवानां रक्तवर्णं भयावहं नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितं। शङ्खचक्रगदाकूर्मः शङ्खो यत्र प्रदृश्यते शङ्खवर्णस्य देवानां वामे देवस्य लक्षणं। दामोदरं तथा स्थूलं मध्ये चक्रं प्रतिष्ठितं पूर्णद्वारेण संकीर्णा पीतरेखा च दृश्यते। छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः कपटे च महादुःखं शूलाग्रे तूरणं ध्रुवं ललाटे शेषभोगस्तु शिरोपरि सुकाञ्चनं। चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणं। वामपार्श्वे च वै चक्रे कृष्णवर्णस्तु पिङ्गलं लक्ष्मीनृसिंहदेवानां पृथग्वर्णस्तु दृश्यते। लम्बोष्ठे च दरिद्रं स्यात्
पिङ्गले हानिरेव च लग्नचक्रे भवेद्व्याधिर्विदारे मरणं ध्रुवम् पादोदकं च निर्माल्यं मस्तके धारयेत् सदा विष्णोर्दृष्टं भक्षितव्यं तुलसीदलमिश्रितं कल्पकोटिसहस्राणि वैकुण्ठे वसति सदा शालिग्रामशिलाबिन्दुर्हत्याकोटिविनाशनः तस्मात् सम्पूजयेद्ध्यात्वा पूजितं चापि सर्वदा शालिग्रामशिलास्तोत्रं यः पठेच्च द्विजोत्तमः स गच्छेत् परमं स्थानं यत्र लोकेश्वरो हरिः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति दशावतारो देवानां पृथग्वर्णस्तु दृश्यते ईप्सितं लभते राज्यं विष्णुपूजामनुक्रमात् कोट्यो हि ब्रह्महत्यानाम् अगम्यागम्यकोटयः ताः सर्वा नाशमायान्ति विष्णोर्नैवेद्यभक्षणात् विष्णोः पादोदकं पीत्वा कोटिजन्माघनाशनं तस्मादष्टगुणं पापं भूमौ बिन्दुनिपातनात् अथ श्री दामोदराष्टकम् दामोदराय कृष्णाय करे वंशीधराय च उदरे दामबद्धाय बालकृष्णाय ते नमः ऊलूखलेन सम्बद्ध उदरेऽपि च बन्धनं मुक्तिदाता स्वयं बद्ध अन्यान् लोकान् विमुक्तये यमलार्जुनयोत्पाट्य नलकूवरमुक्तये मणिग्रीवाय मोक्षं च ददन्तं तं नमाम्यहम् रिङ्गयं च समागच्छन् नङ्गणे यशोदाग्रतः पालायन परं देवं दामोदरं नमाम्यहम् ऊलूखलोपर्यारुह्य नवनीतं च भुञ्जयन् मर्कटान्नपि दत्तं तं बालकृष्णं नमाम्यहम् दधिभाण्डं खण्डयित्वा पलायित्वा गतोऽन्यतः नवनीतं चौरकं तं दामोदरं नमाम्यहम् दामोदरेति नामस्तु लोकान्मुक्तिप्रदायकं तेन तं संस्मरेन्नित्यं भवबन्धविमुक्तये यशोदायष्टिकां धृत्वा भीषयन्ती भयापहं भयभीताय कृष्णाय दामोदराय ते नमः दामोदराष्टकं नित्यं ये पठन्ति नरा भुवि ते भवबन्धनिर्मुक्ता यान्ति तं परमं पदम् श्रीनारायणार्पणमस्तु। अथ श्री नारायण हृदय स्तोत्रम्। ॐ अस्य श्री नारायण हृदय स्तोत्र महामन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः नारायणो देवता नारायण प्रीत्यर्थे जपे विनियोगः। ॐ नारायणः परं ज्योतिः आत्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोऽस्तुते नारायणः परो देवो धाता नारायणः परः नारायणः परो धाता नारायण नमोऽस्तुते नारायणः परं धाम ध्यानं नारायणः परः नारायण परो धर्मो नारायण नमोऽस्तुते नारायणः परो देवो विद्या नारायणः परः विश्वं नारायणः साक्षान् नारायण नमोऽस्तुते नारायणाद्विधिर्जातो जातो नारायणाद्भवः जातो नारायणादिन्द्रो नारायण नमोऽस्तुते रविर्नारायणस्तेजः चन्द्रो नारायणो महः
वह निर्नारायणः साक्षात् नारायण नमोस्तुते। नारायण उपास्यः स्यात् गुरुर्नारायणः परः। नारायणः परो बोधो नारायण नमोस्तुते। नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखम्। हरिर्नारायणः शुद्धिर्नारायण नमोस्तुते। निगमावेदितानन्त कल्याणगुणवारिधे नारायण नमस्तेस्तु। नरकारणवतारक जन्म मृत्युजरा व्याधि पारतन्त्र्यादिभिः सदा दोषैरस्पृष्टरूपाय नारायण नमोस्तुते। वेदशास्त्रार्थविज्ञान साध्यभक्तेकगोचर नारायण नमस्तेस्तु। मामुद्धर भवार्णवात् नित्यानन्दमहोदार परात्पर जगत्पते नारायण नमस्तेस्तु। मोक्षसाम्राज्यदायिने आब्रह्मस्तम्भपर्यन्तम् अखिलात्ममहाश्रय सर्वभूतात्मभूतात्मन् नारायण नमोस्तुते। पालिताशेषलोकाय पुण्यश्रवणकीर्तन नारायण नमस्तेस्तु। प्रलयोदकशायिने निरस्तसर्वदोषाय भक्त्यादिगुणदायिने नारायण नमस्तेस्तु। त्वां विना नहि मे गतिः। धर्मार्थकाममोक्षाख्य पुरुषार्थप्रदायिने नारायण नमस्तेस्तु। पुनस्तेस्तु नमो नमः। नारायण त्वमेवासि दहराख्ये हृदि स्थितः। प्रेरिता प्रेर्यमाणानां त्वया प्रेरितमानसः। त्वदाज्ञां शिरसा कृत्वा भजामि जनपावनां। नानोपासनमार्गाणां भवकृद्भावबोधकः। भावार्थकृद्भवातीतो भवसौख्यप्रदो मम। त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं। त्वदधिष्ठानमात्रेण सा वै सर्वार्थकारिणी। त्वमेव तां पुरस्कृत्य मम कामान् समर्थय। न मे त्वदन्यस्त्रातास्ति त्वदन्यं न हि दैवतं। त्वदन्यं न हि जानामि पालकं पुण्यवर्धनं। यावत् सांसारिको भावो मनस्थो भावनात्मकः तावत् सिद्धिर्भवेत् साध्या सर्वदा सर्वदा विभो। पापिनामहमेकाग्रो दयालूनां त्वमग्रणीः। दयनीयो मदन्योऽस्ति तव कोत्र जगत्त्रये। त्वयाहं नैव सृष्टश्चेत् न स्यात् तव दयालुता। आमयो वा न सृष्टश्चेत् औषधस्य वृथोदयः। पापसङ्गपरिश्रान्तः पापात्मा पापरूपधृक्। त्वदन्यः कोत्र पापेभ्यः त्रातास्ति जगतीतले। त्वमेव माता च पिता त्वमेव। त्वमेव बन्धुश्च सखा त्वमेव। त्वमेव विद्या द्रविणं त्वमेव। त्वमेव सर्वं मम देवदेव। प्रार्थनादशकं चैव मूलाष्टकमतः परं। यः पठेत् शृणुयान्नित्यं तस्य लक्ष्मीः स्थिरा भवेत्। नारायणस्य हृदयं सर्वाभीष्टफलप्रदं। लक्ष्मीहृदयकं स्तोत्रं यदि चैतद्विना कृतं तत्सर्वं निष्फलं प्रोक्तं। लक्ष्मीः क्रुध्यति सर्वदा। एतत् संकलितं स्तोत्रं सर्वाभीष्टफलप्रदं। जपेत् संकलितं कृत्वा सर्वाभीष्टमवाप्नुयात्। नारायणस्य हृदयम् आदौ जप्त्वा ततः परं लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणं पुनः। पुनर्नारायणं जप्त्वा पुनर्लक्ष्मीनुतिं जपेत्।
तद्वद्धोमादिकं कुर्यात् एतत् सङ्कलितं शुभम् एवं मध्ये द्विवारेण जपेत् सङ्कलितं शुभम् लक्ष्मीहृदयके स्तोत्रे सर्वमन्यत् प्रकाशितं सर्वान् कामान् वाप्नोति आधिव्याधिभयं हरेत् गोप्यमेतत् सदा कुर्यात् न सर्वत्र प्रकाशयेत् इति गुह्यतमं शास्त्रं प्रोक्तं ब्रह्मादिभिः पुरा लक्ष्मीहृदयप्रोक्तेन विधिना साधयेत् सुधिः तस्मात् सर्वप्रयत्नेन साधयेत् गोपयेत् सुधिः यत्रैतत् पुस्तकं तिष्ठेत् लक्ष्मीनारायणात्मकं भूतपैशाचवेताल भयं नैव तु सर्वदा भृगुवारे तथा रात्रौ पूजयेत् पुस्तकद्वयं सर्वदा सर्वदा स्तुत्यं गोपयेत् साधयेत् सुधिः गोपनात् साधनान् लोके धन्यो भवति तत्त्वतः। अथ श्री हरि स्तोत्रम्। गोविन्दं गोकुलानन्दं गोपालं गोपीवल्लभं गोवर्धनोद्धरं धीरं तं वन्दे गोमतीप्रियं नारायणं निराकारं नरवीरं नरोत्तमं नृसिंहं नागनाथं च तं वन्दे नरकान्तकं पीताम्बरं पद्मनाभं पद्माक्षं पुरुषोत्तमं पवित्रं परमानन्दं तं वन्दे परमेश्वरं राघवं रामचन्द्रं च रावणारिं रमापतिं राजीवलोचनं रामं तं वन्दे रघुनन्दनं वामनं विश्वरूपं च वासुदेवं च विठ्ठलं विश्वेश्वरं विभुं व्यासं तं वन्दे वेदवल्लभं दामोदरं दिव्यसिंहं दयालुं दीननायकं दैत्यारिं देवदेवेशं तं वन्दे देवकीसुतं मुरारिं माधवं मत्स्यं मुकुन्दं मुष्टिमर्दनं मुञ्जकेशं महाबाहुं तं वन्दे मधुसूदनं केशवं कमलाकान्तं कामेशं कौस्तुभप्रियं कौमोदकीधरं कृष्णं तं वन्दे कौरवान्तकं भूधरं भुवनानन्दं भूतेशं भूतनायकं भावनैकं भुजङ्गेशं तं वन्दे भवनाशनं जनार्दनं जगन्नाथं जगज्जाड्यविनाशकं जमदग्निं परं ज्योतिस् तं वन्दे जलशायिनं चतुर्भुजं चिदानन्दं मल्लचाणूरमर्दनं चराचरगुरुं देवं तं वन्दे चक्रपाणिनं श्रियःकरं श्रियोनाथं श्रीधरं श्रीवरप्रदं श्रीवत्सलधरं सौम्यं तं वन्दे श्रीसुरेश्वरं योगीश्वरं यज्ञपतिं यशोदानन्ददायकं यमुनाजलकल्लोलं तं वन्दे यदुनायकं शालिग्रामशिलाशुद्धं शङ्खचक्रोपशोभितं सुरासुरैः सदा सेव्यं तं वन्दे साधुवल्लभं त्रिविक्रमं तपोमूर्तिं त्रिविधघौघनाशनं त्रिस्थलं तीर्थराजेन्द्रं तं वन्दे तुलसीप्रियम् अनन्तमादिपुरुषम् अच्युतं च वरप्रदम् आनन्दं च सदानन्दं तं वन्दे चाघनाशनं लीलया धृतभूभारं लोकसत्त्वैकवन्दितं लोकेश्वरं च श्रीकान्तं तं वन्दे लक्ष्मणप्रियं हरिं च हरिणाक्षं च हरिनाथं हरप्रियं हलायुधसहायं च तं वन्दे हनुमत्पतिं
हरिनाम कृता माला पवित्रा पापनाशिनी बलिराजेन्द्रेण चोक्ता कंठे धार्या प्रयत्नतः। अथ श्री तुलसी स्तोत्रम्। जगद्धात्री नमस्तुभ्यं विष्णोश्च प्रियवल्लभे यतो ब्रह्मादयो देवाः सृष्टिस्थित्यन्तकारिणः। नमस्तुलसी कल्याणी नमो विष्णुप्रिये शुभे नमो मोक्षप्रदे देवी नमः सम्पत्प्रदायिके। तुलसी पातु मां नित्यं सर्वापद्भ्योऽपि सर्वदा कीर्तितापि स्मृता वापि पवित्रयति मानवम्। नमामि शिरसा देवीं तुलसीं विलसत्तनुं यां दृष्ट्वा पापिनो मर्त्या मुच्यन्ते सर्वकिल्बिषात्। तुलस्या रक्षितं सर्वं जगदेतच्चराचरम् या विनिहन्ति पापानि दृष्ट्वा वा पापिभिर्नरैः। नमस्तुलस्यतितरां यस्यै बद्धाञ्जलिं कलौ कलयन्ति सुखं सर्वं स्त्रियो वैश्यास्तथा परे। तुलस्या नापरं किञ्चित् दैवतं जगतीतले यथा पवित्रितो लोको विष्णुसङ्गेन वैष्णवः। तुलस्याः पल्लवं विष्णोः शिरस्यारोपितं कलौ आरोपयति सर्वाणि श्रेयांसि वरमस्तके। तुलस्यां सकला देवा वसन्ति सततं यतः अतस्तामर्चयेल्लोके सर्वान् देवान् समर्चयन्। नमस्तुलसी सर्वज्ञे पुरुषोत्तमवल्लभे पाहि मां सर्वपापेभ्यः सर्वसम्पत्प्रदायिके। इति स्तोत्रं पुरा गीतं पुण्डरीकेण धीमता विष्णुमर्चयता नित्यं शोभनैस्तुलसीदलैः। तुलसी श्रीर्महालक्ष्मीर्विद्या विद्यायशस्विनी धर्म्या धर्मानना देवी देवी देवमनःप्रिया लक्ष्मी प्रियसखी देवी द्यौर्भूमिरचलाचला। षोडशैतानि नामानि तुलस्याः कीर्तयन्नरः लभते सुतरां भक्तिम् अन्ते विष्णुपदं लभेत्। तुलसी भूर्महालक्ष्मीः पद्मिनी श्रीर्हरिप्रिया तुलसी श्रीसखिशुभे पापहारिणि पुण्यदे। नमस्ते नारदनुते नारायण मनःप्रिये। अथ श्री शालिग्राम स्तोत्रम्। अस्य श्री शालिग्राम स्तोत्रमन्त्रस्य श्री भगवान् ऋषिः श्रीनारायणो देवता अनुष्टुप् छन्दः। श्री शालिग्राम स्तोत्रमन्त्र जपे विनियोगः। युधिष्ठिर उवाच श्रीदेवदेव देवेश देवतार्चनमुत्तमं तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तम। श्रीभगवानुवाच गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे दशयोजनविस्तीर्णा महाक्षेत्रवसुन्धरा। शालिग्रामो भवेद्देवो देवी द्वारावती भवेत्। उभयोः सङ्गमो यत्र मुक्तिस्तत्र न संशयः। शालिग्रामशिला यत्र यत्र द्वारावती शिला उभयोः सङ्गमो यत्र मुक्तिस्तत्र न संशयः। आजन्मकृतपापानां प्रायश्चित्तं य इच्छति शालिग्रामशिलावारि पापहारि नमोऽस्तु ते। अकालमृत्युहरणं सर्वव्याधिविनाशनं विष्णोः पादोदकं पीत्वा शिरसा धारयाम्यहम्। शङ्खमध्ये स्थितं तोयं भ्रामितं केशवोपरि अङ्गलग्नं मनुष्याणां ब्रह्महत्यादिकं दहेत्।
स्नानोदकं पिबेन्नित्यं चक्राङ्कितशिलोद्भवां प्रक्षाल्य शुद्धं तत्तोऽयं ब्रह्महत्यां व्यपोहति अग्निष्टोमसहस्राणि वाजपेयशतानि च सम्यक् फलमवाप्नोति विष्णोर्नैवेद्यभक्षणात् नैवेद्ययुक्तां तुलसीं च मिश्रितां विशेषतः पादजलेन विष्णोः योष्णाति नित्यं पुरतो मुरारिः प्राप्नोति यज्ञायुतकोटिपुण्यं खण्डिता स्फुटिता भिन्ना वह्निदग्धा तथैव च शालिग्रामशिला यत्र तत्र दोषो न विद्यते न मन्त्रः पूजनं नैव न तीर्थं न च भावना न स्तुतिर्नोपचारश्च शालिग्रामशिलार्चने ब्रह्महत्यादिकं पापं मनोवाक्कायसम्भवं शीघ्रं नश्यति तत्सर्वं शालिग्रामशिलार्चनात् नानावर्णमयं चैव नानाभोगेन वेष्टितं तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम् नारायणोद्भवो देवश्चक्रमध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम् कृष्णे शिलातले यत्र सूक्ष्मं चक्रं च दृश्यते सौभाग्यं सन्ततिं धत्ते सर्वसौख्यं ददाति च वासुदेवस्य चिह्नानि दृष्ट्वा पापैः प्रमुच्यते श्रीधरः सुकरे वामे हरिद्वर्णस्तु दृश्यते वराहरूपिणं देवं कूर्माङ्गैरपि चिह्नितं गोपदं तत्र दृश्येत वाराहं वामनं तथा पीतवर्णं तु देवानां रक्तवर्णं भयावहं नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितं शङ्खचक्रगदाकूर्मः शङ्खो यत्र प्रदृश्यते शङ्खवर्णस्य देवानां वामे देवस्य लक्षणं दामोदरं तथा स्थूलं मध्ये चक्रं प्रतिष्ठितं पूर्णद्वारेण संकीर्णा पीतरेखा च दृश्यते छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः कपटे च महादुःखं शूलाग्रे तूरणं ध्रुवं ललाटे शेषभोगस्तु शिरोपरि सुकाञ्चनं चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणं वामपार्श्वे च वै चक्रे कृष्णवर्णस्तु पिङ्गलं लक्ष्मीनृसिंहदेवानां पृथग्वर्णस्तु दृश्यते लम्बोष्ठे च दरिद्रं स्यात् पिङ्गले हानिरेव च लग्नचक्रे भवेद्व्याधिर्विदारे मरणं ध्रुवं पादोदकं च निर्माल्यं मस्तके धारयेत् सदा विष्णोर्दृष्टं भक्षितव्यं तुलसीदलमिश्रितं कल्पकोटिसहस्राणि वैकुण्ठे वसति सदा शालिग्रामशिलाबिन्दुर्हत्याकोटिविनाशनः तस्मात् सम्पूजयेद्ध्यात्वा पूजितं चापि सर्वदा शालिग्रामशिलास्तोत्रं यः पठेच्च द्विजोत्तमः स गच्छेत् परमं स्थानं यत्र लोकेश्वरो हरिः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति दशावतारो देवानां पृथग्वर्णस्तु दृश्यते ईप्सितं लभते राज्यं विष्णुपूजामनुक्रमात् कोट्यो हि ब्रह्महत्यानाम् अगम्यागम्यकोटयः ताः सर्वा नाशमायान्ति विष्णोर्नैवेद्यभक्षणात् विष्णोः पादोदकं पीत्वा कोटिजन्माघनाशनं तस्मादष्टगुणं पापं भूमौ बिन्दुनिपातनात्। अथ श्री दामोदराष्टकम्।
दामोदराय कृष्णाय करे वंशीधराय च उदरे दामबद्धाय बालकृष्णाय ते नमः। ऊलूखलेन सम्बद्ध उदरेऽपि च बन्धनं मुक्तिदाता स्वयं बद्ध अन्यान् लोकान् विमुक्तये। यमलार्जुनयोत्पाट्य नलकूवरमुक्तये मणिग्रीवाय मोक्षं च ददन्तं तं नमाम्यहम्। रिङ्गयं च समागच्छन् नङ्गणे यशोदाग्रतः पालायन परं देवं दामोदरं नमाम्यहम्। ऊलूखलोपर्यारुह्य नवनीतं च भुञ्जयन् मर्कटान्नपि दत्तं तं बालकृष्णं नमाम्यहम्। दधिभाण्डं खण्डयित्वा पलायित्वा गतोऽन्यतः नवनीतं चौरकं तं दामोदरं नमाम्यहम्। दामोदरेति नामस्तु लोकान्मुक्तिप्रदायकं तेन तं संस्मरेन्नित्यं भवबन्धविमुक्तये। यशोदायष्टिकां धृत्वा भीषयन्ती भयापहं भयभीताय कृष्णाय दामोदराय ते नमः। दामोदराष्टकं नित्यं ये पठन्ति नरा भुवि ते भवबन्धनिर्मुक्ता यान्ति तं परमं पदम्। श्रीनारायणार्पणमस्तु। अथ श्रीनारायण हृदय स्तोत्रम्। ॐ अस्य श्रीनारायण हृदय स्तोत्र महामन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः। नारायणो देवता नारायण प्रीत्यर्थे जपे विनियोगः। ॐ नारायणः परं ज्योतिः आत्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोऽस्तुते। नारायणः परो देवो धाता नारायणः परः नारायणः परो धाता नारायण नमोऽस्तुते। नारायणः परं धाम ध्यानं नारायणः परः नारायण परो धर्मो नारायण नमोऽस्तुते। नारायणः परो देवो विद्या नारायणः परः विश्वं नारायणः साक्षान् नारायण नमोऽस्तुते। नारायणाद्विधिर्जातो जातो नारायणाद्भवः जातो नारायणादिन्द्रो नारायण नमोऽस्तुते। रविर्नारायणस्तेजः चन्द्रो नारायणो महः वह्निर्नारायणः साक्षात् नारायण नमोऽस्तुते। नारायण उपास्यः स्यात् गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोऽस्तुते। नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखम् हरिर्नारायणः शुद्धिर्नारायण नमोऽस्तुते। निगमावेदितानन्त कल्याणगुणवारिधे नारायण नमस्तेस्तु नरकारणवतारक जन्ममृत्युजराव्याधि पारतन्त्र्यादिभिः सदा दोषैरस्पृष्टरूपाय नारायण नमोऽस्तुते। वेदशास्त्रार्थविज्ञान साध्यभक्तेकगोचर नारायण नमस्तेस्तु मामुद्धर भवार्णवात् नित्यानन्दमहोदार परात्पर जगत्पते नारायण नमस्तेस्तु मोक्षसाम्राज्यदायिने आब्रह्मस्तम्भपर्यन्तम् अखिलात्ममहाश्रय सर्वभूतात्मभूतात्मन् नारायण नमोऽस्तुते। पालिताशेषलोकाय पुण्यश्रवणकीर्तन नारायण नमस्तेस्तु प्रलयोदकशायिने
निरस्तसर्वदोषाय भक्त्यादिगुणदायिने नारायण नमस्तेस्तु त्वां विना नहि मे गतिः। धर्मार्थकाममोक्षाख्य पुरुषार्थप्रदायिने नारायण नमस्तेस्तु पुनस्तेस्तु नमो नमः। नारायण त्वमेवासि दहराख्ये हृदि स्थितः प्रेरिता प्रेर्यमाणानां त्वया प्रेरितमानसः त्वदाज्ञां शिरसा कृत्वा भजामि जनपावनां नानोपासनमार्गाणां भवकृद्भावबोधकः भावार्थकृद्भवातीतो भवसौख्यप्रदो मम त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं त्वदधिष्ठानमात्रेण सा वै सर्वार्थकारिणी त्वमेव तां पुरस्कृत्य मम कामान् समर्थय न मे त्वदन्यस्त्रातास्ति त्वदन्यं न हि दैवतां त्वदन्यं न हि जानामि पालकं पुण्यवर्धनं यावत् सांसारिको भावो मनस्थो भावनात्मकः तावत् सिद्धिर्भवेत् साध्या सर्वदा सर्वदा विभो पापिनामहमेकाग्रो दयालूनां त्वमग्रणीः दयनीयो मदन्योऽस्ति तव कोऽत्र जगत्त्रये त्वयाहं नैव सृष्टश्चेत् न स्यात् तव दयालुता आमयो वा न सृष्टश्चेत् औषधस्य वृथोदयः पापसङ्गपरिश्रान्तः पापात्मा पापरूपधृक् त्वदन्यः कोऽत्र पापेभ्यः त्रातास्ति जगतीतले त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्याद्रविणं त्वमेव सर्वं मम देवदेव प्रार्थनादशकं चैव मूलाष्टकमतः परं यः पठेत् शृणुयान्नित्यं तस्य लक्ष्मीः स्थिरा भवेत् नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं यदि चैतद्विना कृतं तत्सर्वं निष्फलं प्रोक्तं लक्ष्मीः क्रुध्यति सर्वदा एतत् संकलितं स्तोत्रं सर्वाभीष्टफलप्रदं जपेत् संकलितं कृत्वा सर्वाभीष्टमवाप्नुयात् नारायणस्य हृदयम् आदौ जप्त्वा ततः परं लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणं पुनः पुनर्नारायणं जप्त्वा पुनर्लक्ष्मीनुतिं जपेत् तद्वद्धोमादिकं कुर्यात् एतत् संकलितं शुभम् एवं मध्ये द्विवारेण जपेत् संकलितं शुभम् लक्ष्मीहृदयके स्तोत्रे सर्वमन्यत् प्रकाशितं सर्वान् कामान् वाप्नोति आधिव्याधिभयं हरेत् गोप्यमेतत् सदा कुर्यात् न सर्वत्र प्रकाशयेत् इति गुह्यतमं शास्त्रं प्रोक्तं ब्रह्मादिभिः पुरा लक्ष्मीहृदयप्रोक्तेन विधिना साधयेत् सुधिः तस्मात् सर्वप्रयत्नेन साधयेत् गोपयेत् सुधिः यत्रैतत् पुस्तकं तिष्ठेत् लक्ष्मीनारायणात्मकं भूतपैशाच वेताल भयं नैव तु सर्वदा भृगुवारे तथा रात्रौ पूजयेत् पुस्तकद्वयं सर्वदा सर्वदा स्तुत्यं गोपयेत् साधयेत् सुधिः गोपनात् साधनान् लोके धन्यो भवति तत्त्वतः। अथ श्री हरि स्तोत्रम्। गोविन्दं गोकुलानन्दं गोपालं गोपीवल्लभं गोवर्धनोद्धरं धीरं तं वन्दे गोमतीप्रियं
नारायणं निराकारं नरवीरं नरोत्तमं नृसिंहं नागनाथं च तं वन्दे नरकान्तकं पीताम्बरं पद्मनाभं पद्माक्षं पुरुषोत्तमं पवित्रं परमानन्दं तं वन्दे परमेश्वरं राघवं रामचन्द्रं च रावणारिं रमापतिं राजीवलोचनं रामं तं वन्दे रघुनन्दनं वामनं विश्वरूपं च वासुदेवं च विठ्ठलं विश्वेश्वरं विभुं व्यासं तं वन्दे वेदवल्लभं दामोदरं दिव्यसिंहं दयालुं दीननायकं दैत्यारिं देवदेवेशं तं वन्दे देवकीसुतं मुरारिं माधवं मत्स्यं मुकुन्दं मुष्टिमर्दनं मुञ्जकेशं महाबाहुं तं वन्दे मधुसूदनं केशवं कमलाकान्तं कामेशं कौस्तुभप्रियं कौमोदकीधरं कृष्णं तं वन्दे कौरवान्तकं भूधरं भुवनानन्दं भूतेशं भूतनायकं भावनैकं भुजङ्गेशं तं वन्दे भवनाशनं जनार्दनं जगन्नाथं जगज्जाड्यविनाशकं जमदग्निं परं ज्योतिस्तं वन्दे जलशायिनं चतुर्भुजं चिदानन्दं मल्लचाणूरमर्दनं चराचरगुरुं देवं तं वन्दे चक्रपाणिनं श्रियःकरं श्रियोनाथं श्रीधरं श्रीवरप्रदं श्रीवत्सलधरं सौम्यं तं वन्दे श्रीसुरेश्वरं योगीश्वरं यज्ञपतिं यशोदानन्ददायकं यमुनाजलकल्लोलं तं वन्दे यदुनायकं शालिग्रामशिलाशुद्धं शङ्खचक्रोपशोभितं सुरासुरैः सदा सेव्यं तं वन्दे साधुवल्लभं त्रिविक्रमं तपोमूर्तिं त्रिविधघौघनाशनं त्रिस्थलं तीर्थराजेन्द्रं तं वन्दे तुलसीप्रियम् अनन्तमादिपुरुषम् अच्युतं च वरप्रदम् आनन्दं च सदानन्दं तं वन्दे चाघनाशनं लीलया धृतभूभारं लोकसत्त्वैकवन्दितं लोकेश्वरं च श्रीकान्तं तं वन्दे लक्ष्मणप्रियं हरिं च हरिणाक्षं च हरिनाथं हरप्रियं हलायुधसहायं च तं वन्दे हनुमत्पतिं हरिनामकृतामाला पवित्रा पापनाशिनी बलिराजेन्द्रेण चोक्ता कण्ठे धार्या प्रयत्नतः। अथ श्री तुलसी स्तोत्रम्। जगद्धात्री नमस्तुभ्यं विष्णोश्च प्रियवल्लभे यतो ब्रह्मादयो देवाः सृष्टिस्थित्यन्तकारिणः नमस्तुलसी कल्याणी नमो विष्णुप्रिये शुभे नमो मोक्षप्रदे देवी नमः सम्पत्प्रदायिके तुलसी पातु मां नित्यं सर्वापद्भ्योऽपि सर्वदा कीर्तितापि स्मृता वापि पवित्रयति मानवं नमामि शिरसा देवीं तुलसीं विलसत्तनुं यां दृष्ट्वा पापिनो मर्त्या मुच्यन्ते सर्वकिल्बिषात् तुलस्या रक्षितं सर्वं जगदेतच्चराचरं या विनिहन्ति पापानि दृष्ट्वा वा पापिभिर्नरैः नमस्तुलस्यतितरां यस्यै बद्धाञ्जलिं कलौ कलयन्ति सुखं सर्वं स्त्रियो वैश्यास्तथा परे तुलस्या नापरं किञ्चित् दैवतं जगतीतले यथा पवित्रितो लोको
विष्णुसङ्गेन वैष्णवः तुलस्याः पल्लवं विष्णोः शिरस्यारोपितं कलौ आरोपयति सर्वाणि श्रेयांसि वरमस्तके तुलस्यां सकला देवा वसन्ति सततं यतः अतस्तामर्चयेल्लोके सर्वान् देवान् समर्चयन् नमस्तुलसी सर्वज्ञे पुरुषोत्तमवल्लभे पाहि मां सर्वपापेभ्यः सर्वसम्पत्प्रदायिके इति स्तोत्रं पुरा गीतं पुण्डरीकेण धीमता विष्णुमर्चयता नित्यं शोभनैस्तुलसीदलैः तुलसी श्रीर्महालक्ष्मीर्विद्या विद्या यशस्विनी धर्म्या धर्मानना देवी देवी देवमनः प्रिया लक्ष्मी प्रिय सखी देवी द्यौर्भूमिरचलाचला षोडशैतानि नामानि तुलस्याः कीर्तयन्नरः लभते सुतरां भक्तिम् अन्ते विष्णुपदं लभेत् तुलसी भूर्महालक्ष्मीः पद्मिनी श्रीर्हरिप्रिया तुलसी श्री सखी शुभे पापहारिणि पुण्यदे नमस्ते नारदनुते नारायण मनः प्रिये। अथ श्री शालिग्राम स्तोत्रम्। अस्य श्री शालिग्राम स्तोत्र मंत्रस्य श्री भगवान् ऋषिः श्रीनारायणो देवता अनुष्टुप् छन्दः श्री शालिग्राम स्तोत्र मंत्र जपे विनियोगः। युधिष्ठिर उवाच श्रीदेव देव देवेश देवतार्चनमुत्तमां तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तम। श्रीभगवानुवाच गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे 10 योजन विस्तीर्णा महाक्षेत्रवसुन्धरा शालिग्रामो भवेद्देवो देवी द्वारावती भवेत् उभयोः सङ्गमो यत्र मुक्तिस्तत्र न संशयः शालिग्रामशिला यत्र यत्र द्वारावती शिला उभयोः सङ्गमो यत्र मुक्तिस्तत्र न संशयः आजन्मकृतपापानां प्रायश्चित्तं य इच्छति शालिग्रामशिलावारि पापहारि नमोऽस्तुते अकालमृत्युहरणं सर्वव्याधिविनाशनं विष्णोः पादोदकं पीत्वा शिरसा धारयाम्यहं शङ्खमध्ये स्थितं तोयं भ्रामितं केशवोपरि अङ्गलग्नं मनुष्याणां ब्रह्महत्यादिकं दहेत् स्नानोदकं पिबेन्नित्यं चक्राङ्कितशिलोद्भवां प्रक्षाल्य शुद्धं तत्तोयं ब्रह्महत्यां व्यपोहति अग्निष्टोमसहस्राणि वाजपेयशतानि च सम्यक् फलमवाप्नोति विष्णोर्नैवेद्यभक्षणात् नैवेद्ययुक्तां तुलसीं च मिश्रितां विशेषतः पादजलेन विष्णोः योष्णाति नित्यं पुरतो मुरारिः प्राप्नोति यज्ञायुतकोटिपुण्यं खण्डिता स्फुटिता भिन्ना वह्निदग्धा तथैव च शालिग्रामशिला यत्र तत्र दोषो न विद्यते न मन्त्रः पूजनं नैव न तीर्थं न च भावना न स्तुतिर्नोपचारश्च शालिग्रामशिलार्चने ब्रह्महत्यादिकं पापं मनोवाक्काय सम्भवं शीघ्रं नश्यति तत्सर्वं शालिग्रामशिलार्चनात् नानावर्णमयं चैव नानाभोगेन वेष्टितं तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं नारायणोद्भवो देवश्चक्रमध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं
कृष्णे शिलातले यत्र सूक्ष्मं चक्रं च दृश्यते सौभाग्यं सन्ततिं धत्ते सर्वसौख्यं ददाति च वासुदेवस्य चिह्नानि दृष्ट्वा पापैः प्रमुच्यते श्रीधरः सुकरे वामे हरिद्वर्णस्तु दृश्यते वराहरूपिणं देवं कूर्माङ्गैरपि चिह्नितं गोपदं तत्र दृश्येत वाराहं वामनं तथा पीतवर्णं तु देवानां रक्तवर्णं भयावहं नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितं शङ्खचक्रगदाकूर्मः शङ्खो यत्र प्रदृश्यते शङ्खवर्णस्य देवानां वामे देवस्य लक्षणं दामोदरं तथा स्थूलं मध्ये चक्रं प्रतिष्ठितं पूर्णद्वारेण संकीर्णा पीतरेखा च दृश्यते छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः कपटे च महादुःखं शूलाग्रे तूरणं ध्रुवं ललाटे शेषभोगस्तु शिरोपरि सुकाञ्चनं चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणं वामपार्श्वे च वै चक्रे कृष्णवर्णस्तु पिङ्गलं लक्ष्मीनृसिंहदेवानां पृथग्वर्णस्तु दृश्यते लम्बोष्ठे च दरिद्रं स्यात् पिङ्गले हानिरेव च लग्नचक्रे भवेद्व्याधिर्विदारे मरणं ध्रुवं पादोदकं च निर्माल्यं मस्तके धारयेत् सदा विष्णोर्दृष्टं भक्षितव्यं तुलसीदलमिश्रितं कल्पकोटिसहस्राणि वैकुण्ठे वसति सदा शालिग्रामशिलाबिन्दुर्हत्याकोटिविनाशनः तस्मात् सम्पूजयेद्ध्यात्वा पूजितं चापि सर्वदा शालिग्रामशिलास्तोत्रं यः पठेच्च द्विजोत्तमः स गच्छेत् परमं स्थानं यत्र लोकेश्वरो हरिः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति दशावतारो देवानां पृथग्वर्णस्तु दृश्यते ईप्सितं लभते राज्यं विष्णुपूजामनुक्रमात् कोट्यो हि ब्रह्महत्यानाम् अगम्यागम्यकोटयः ताः सर्वा नाशमायान्ति विष्णोर्नैवेद्यभक्षणात् विष्णोः पादोदकं पीत्वा कोटिजन्माघनाशनं तस्मादष्टगुणं पापं भूमौ बिन्दुनिपातनात् अथ श्री दामोदराष्टकम् दामोदराय कृष्णाय करे वंशीधराय च उदरे दामबद्धाय बालकृष्णाय ते नमः ऊलूखलेन सम्बद्ध उदरेऽपि च बन्धनं मुक्तिदाता स्वयं बद्ध अन्यान् लोकान् विमुक्तये यमलार्जुनयोत्पाट्य नलकूवरमुक्तये मणिग्रीवाय मोक्षं च ददन्तं तं नमाम्यहं रिङ्गयं च समागच्छन् नङ्गणे यशोदाग्रतः पालायन परं देवं दामोदरं नमाम्यहम् ऊलूखलोपर्यारुह्य नवनीतं च भुञ्जयन् मर्कटान्नपि दत्तं तं बालकृष्णं नमाम्यहम् दधिभाण्डं खण्डयित्वा पलायित्वा गतोऽन्यतः नवनीतं चौरकं तं दामोदरं नमाम्यहम् दामोदरेति नामस्तु लोकान्मुक्तिप्रदायकं तेन तं संस्मरेन्नित्यं भवबन्धविमुक्तये यशोदायष्टिकां धृत्वा भीषयन्ती भयापहं भयभीताय कृष्णाय दामोदराय ते नमः
दामोदराष्टकं नित्यं ये पठन्ति नरा भुवि ते भवबन्धनिर्मुक्ता यान्ति तं परमं पदम्। श्रीनारायणार्पणमस्तु। अथ श्रीनारायण हृदय स्तोत्रम्। ॐ अस्य श्री नारायण हृदय स्तोत्र महामन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः नारायणो देवता नारायण प्रीत्यर्थे जपे विनियोगः। ॐ नारायणः परं ज्योतिः आत्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोऽस्तुते। नारायणः परो देवो धाता नारायणः परः नारायणः परो धाता नारायण नमोऽस्तुते। नारायणः परं धाम ध्यानं नारायणः परः नारायण परो धर्मो नारायण नमोऽस्तुते। नारायणः परो देवो विद्या नारायणः परः विश्वं नारायणः साक्षान् नारायण नमोऽस्तुते। नारायणाद्विधिर्जातो जातो नारायणाद्भवः जातो नारायणादिन्द्रो नारायण नमोऽस्तुते। रविर्नारायणस्तेजः चन्द्रो नारायणो महः वह्निर्नारायणः साक्षात् नारायण नमोऽस्तुते। नारायण उपास्यः स्यात् गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोऽस्तुते। नारायणः फलं मोक्षं सिद्धिर्नारायणः सुखं हरिर्नारायणः शुद्धिर्नारायण नमोऽस्तुते। निगमावेदितानन्त कल्याणगुणवारिधे नारायण नमस्तेस्तु नरकारणवतारक जन्म मृत्युजरा व्याधि पारतन्त्र्यादिभिः सदा दोषैरस्पृष्टरूपाय नारायण नमोऽस्तुते। वेदशास्त्रार्थविज्ञान साध्यभक्तेकगोचर नारायण नमस्तेस्तु मामुद्धर भवार्णवात् नित्यानन्दमहोदार परात्पर जगत्पते नारायण नमस्तेस्तु मोक्षसाम्राज्यदायिने आब्रह्मस्तम्भपर्यन्तम् अखिलात्ममहाश्रय सर्वभूतात्मभूतात्मन् नारायण नमोऽस्तुते। पालिताशेषलोकाय पुण्यश्रवणकीर्तन नारायण नमस्तेस्तु प्रलयोदकशायिने निरस्तसर्वदोषाय भक्त्यादिगुणदायिने नारायण नमस्तेस्तु त्वां विना नहि मे गतिः। धर्मार्थकाममोक्षाख्य पुरुषार्थप्रदायिने नारायण नमस्तेस्तु पुनस्तेस्तु नमो नमः। नारायण त्वमेवासि दहराख्ये हृदि स्थितः प्रेरिता प्रेर्यमाणानां त्वया प्रेरितमानसः त्वदाज्ञां शिरसा कृत्वा भजामि जनपावनां नानोपासनमार्गाणां भवकृद्भावबोधकः भावार्थकृद्भवातीतो भवसौख्यप्रदो मम त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं त्वदधिष्ठानमात्रेण सा वै सर्वार्थकारिणी त्वमेव तां पुरस्कृत्य मम कामान् समर्थय न मे त्वदन्यस्त्रातास्ति त्वदन्यं न हि दैवतं त्वदन्यं न हि जानामि पालकं पुण्यवर्धनं यावत् सांसारिको भावो मनस्थो भावनात्मकः तावत् सिद्धिर्भवेत् साध्या सर्वदा सर्वदा विभो पापिनामहमेकाग्रो
दयालूनां त्वमग्रणीः दयनीयो मदन्योऽस्ति तव कोत्र जगत्त्रये त्वयाहं नैव सृष्टश्चेत् न स्यात् तव दयालुता आमयो वा न सृष्टश्चेत् औषधस्य वृथोदयः पापसङ्गपरिश्रान्तः पापात्मा पापरूपधृक् त्वदन्यः कोत्र पापेभ्यः त्रातास्ति जगतीतले त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देवदेव प्रार्थनादशकं चैव मूलाष्टकमतः परं यः पठेत् शृणुयान्नित्यं तस्य लक्ष्मीः स्थिरा भवेत् नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं यदि चैतद्विना कृतं तत्सर्वं निष्फलं प्रोक्तं लक्ष्मीः क्रुध्यति सर्वदा एतत् संकलितं स्तोत्रं सर्वाभीष्टफलप्रदं जपेत् संकलितं कृत्वा सर्वाभीष्टमवाप्नुयात् नारायणस्य हृदयम् आदौ जप्त्वा ततः परं लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणं पुनः पुनर्नारायणं जप्त्वा पुनर्लक्ष्मीनुतिं जपेत् तद्वद्धोमादिकं कुर्यात् एतत् संकलितं शुभम् एवं मध्ये द्विवारेण जपेत् संकलितं शुभम् लक्ष्मीहृदयके स्तोत्रे सर्वमन्यत् प्रकाशितं सर्वान् कामान् वाप्नोति आधिव्याधिभयं हरेत् गोप्यमेतत् सदा कुर्यात् न सर्वत्र प्रकाशयेत् इति गुह्यतमं शास्त्रं प्रोक्तं ब्रह्मादिभिः पुरा लक्ष्मीहृदयप्रोक्तेन विधिना साधयेत् सुधिः तस्मात् सर्वप्रयत्नेन साधयेत् गोपयेत् सुधिः यत्रैतत् पुस्तकं तिष्ठेत् लक्ष्मीनारायणात्मकं भूतपैशाच वेताल भयं नैव तु सर्वदा भृगुवारे तथा रात्रौ पूजयेत् पुस्तकद्वयं सर्वदा सर्वदा स्तुत्यं गोपयेत् साधयेत् सुधिः गोपनात् साधनान् लोके धन्यो भवति तत्त्वतः। अथ श्री हरि स्तोत्रम्। गोविन्दं गोकुलानन्दं गोपालं गोपीवल्लभं गोवर्धनोद्धरं धीरं तं वन्दे गोमतीप्रियं नारायणं निराकारं नरवीरं नरोत्तमं नृसिंहं नागनाथं च तं वन्दे नरकान्तकं पीताम्बरं पद्मनाभं पद्माक्षं पुरुषोत्तमं पवित्रं परमानन्दं तं वन्दे परमेश्वरं राघवं रामचन्द्रं च रावणारिं रमापतिं राजीवलोचनं रामं तं वन्दे रघुनन्दनं वामनं विश्वरूपं च वासुदेवं च विठ्ठलं विश्वेश्वरं विभुं व्यासं तं वन्दे वेदवल्लभं दामोदरं दिव्यसिंहं दयालुं दीननायकं दैत्यारिं देवदेवेशं तं वन्दे देवकीसुतं मुरारिं माधवं मत्स्यं मुकुन्दं मुष्टिमर्दनं मुञ्जकेशं महाबाहुं तं वन्दे मधुसूदनं केशवं कमलाकान्तं कामेशं कौस्तुभप्रियं कौमोदकीधरं कृष्णं तं वन्दे कौरवान्तकं भूधरं भुवनानन्दं भूतेशं भूतनायकं भावनैकं भुजङ्गेशं तं वन्दे भवनाशनं
जनार्दनं जगन्नाथं जगज्जाड्यविनाशकं जमदग्निं परं ज्योतिस्तं वन्दे जलशायिनं चतुर्भुजं चिदानन्दं मल्लचाणूरमर्दनं चराचरगुरुं देवं तं वन्दे चक्रपाणिनां श्रियःकरं श्रियोनाथं श्रीधरं श्रीवरप्रदां श्रीवत्सलधरं सौम्यं तं वन्दे श्रीसुरेश्वरं योगीश्वरं यज्ञपतिं यशोदानन्ददायकं यमुनाजलकल्लोलं तं वन्दे यदुनायकं शालिग्रामशिलाशुद्धं शङ्खचक्रोपशोभितं सुरासुरैः सदा सेव्यं तं वन्दे साधुवल्लभं त्रिविक्रमं तपोमूर्तिं त्रिविधघौघनाशनं त्रिस्थलं तीर्थराजेन्द्रं तं वन्दे तुलसीप्रियम् अनन्तमादिपुरुषम् अच्युतं च वरप्रदम् आनन्दं च सदानन्दं तं वन्दे चाघनाशनं लीलया धृतभूभारं लोकसत्त्वैकवन्दितं लोकेश्वरं च श्रीकान्तं तं वन्दे लक्ष्मणप्रियं हरिं च हरिणाक्षं च हरिनाथं हरप्रियं हलायुधसहायं च तं वन्दे हनुमत्पतिं हरिनामकृता माला पवित्रा पापनाशिनी बलिराजेन्द्रेण चोक्ता कण्ठे धार्या प्रयत्नतः। अथ श्री तुलसी स्तोत्रम्। जगद्धात्री नमस्तुभ्यं विष्णोश्च प्रियवल्लभे यतो ब्रह्मादयो देवाः सृष्टिस्थित्यन्तकारिणः नमस्तुलसी कल्याणी नमो विष्णुप्रिये शुभे नमो मोक्षप्रदे देवी नमः सम्पत्प्रदायिके तुलसी पातु मां नित्यं सर्वापद्भ्योऽपि सर्वदा कीर्तितापि स्मृता वापि पवित्रयति मानवं नमामि शिरसा देवीं तुलसीं विलसत्तनुं यां दृष्ट्वा पापिनो मर्त्या मुच्यन्ते सर्वकिल्बिषात् तुलस्या रक्षितं सर्वं जगदेतच्चराचरं या विनिहन्ति पापानि दृष्ट्वा वा पापिभिर्नरैः नमस्तुलस्यतितरां यस्यै बद्धाञ्जलिं कलौ कलयन्ति सुखं सर्वं स्त्रियो वैश्यास्तथा परे तुलस्या नापरं किञ्चित् दैवतं जगतीतले यथा पवित्रितो लोको विष्णुसङ्गेन वैष्णवः तुलस्याः पल्लवं विष्णोः शिरस्यारोपितं कलौ आरोपयति सर्वाणि श्रेयांसि वरमस्तके तुलस्यां सकला देवा वसन्ति सततं यतः अतस्तामर्चयेल्लोके सर्वान् देवान् समर्चयन् नमस्तुलसी सर्वज्ञे पुरुषोत्तमवल्लभे पाहि मां सर्वपापेभ्यः सर्वसम्पत्प्रदायिके इति स्तोत्रं पुरा गीतं पुण्डरीकेण धीमता विष्णुमर्चयता नित्यं शोभनैस्तुलसीदलैः तुलसी श्रीर्महालक्ष्मीर्विद्या विद्या यशस्विनी धर्म्या धर्मानना देवी देवी देवमनःप्रिया लक्ष्मी प्रियसखी देवी द्यौर्भूमिरचलाचला षोडशैतानि नामानि तुलस्याः कीर्तयन्नरः लभते सुतरां भक्तिम् अन्ते विष्णुपदं लभेत् तुलसी भूर्महालक्ष्मीः पद्मिनी श्रीर्हरिप्रिया तुलसी श्रीसखिशुभे पापहारिणि पुण्यदे नमस्ते नारदनुते नारायण मनःप्रिये।
अथ श्री शालिग्राम स्तोत्र। अस्य श्री शालिग्राम स्तोत्र मंत्रस्य श्री भगवान् ऋषिः श्रीनारायणो देवता अनुष्टुप् छन्दः श्री शालिग्राम स्तोत्र मंत्र जपे विनियोगः। युधिष्ठिर उवाच श्रीदेवदेव देवेश देवतार्चनमुत्तमां तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तम। श्रीभगवानुवाच गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे 10 योजनविस्तीर्णा महाक्षेत्रवसुन्धरा शालिग्रामो भवेद्देवो देवी द्वारावती भवेत् उभयोः संगमो यत्र मुक्तिस्तत्र न संशयः। शालिग्रामशिला यत्र यत्र द्वारावती शिला उभयोः संगमो यत्र मुक्तिस्तत्र न संशयः। आजन्मकृतपापानां प्रायश्चित्तं य इच्छति शालिग्रामशिलावारि पापहारि नमोऽस्तुते। अकालमृत्युहरणं सर्वव्याधिविनाशनं विष्णोः पादोदकं पीत्वा शिरसा धारयाम्यहं। शङ्खमध्ये स्थितं तोयं भ्रामितं केशवोपरि अङ्गलग्नं मनुष्याणां ब्रह्महत्यादिकं दहेत्। स्नानोदकं पिबेन्नित्यं चक्राङ्कितशिलोद्भवं प्रक्षाल्य शुद्धं तत्तोयं ब्रह्महत्यां व्यपोहति। अग्निष्टोमसहस्राणि वाजपेयशतानि च सम्यक् फलमवाप्नोति विष्णोर्नैवेद्यभक्षणात्। नैवेद्ययुक्तां तुलसीं च मिश्रितां विशेषतः पादजलेन विष्णोः योष्णाति नित्यं पुरतो मुरारिः। प्राप्नोति यज्ञायुतकोटिपुण्यं खण्डिता स्फुटिता भिन्ना वह्नि दग्धा तथैव च। शालिग्रामशिला यत्र तत्र दोषो न विद्यते न मन्त्रः पूजनं नैव न तीर्थं न च भावना न स्तुतिर्नोपचारश्च शालिग्रामशिलार्चने। ब्रह्महत्यादिकं पापं मनोवाक्काय संभवं शीघ्रं नश्यति तत्सर्वं शालिग्रामशिलार्चनात्। नानावर्णमयं चैव नानाभोगेन वेष्टितं तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम्। नारायणोद्भवो देवश्चक्रमध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम्। कृष्णे शिलातले यत्र सूक्ष्मं चक्रं च दृश्यते सौभाग्यं सन्ततिं धत्ते सर्वसौख्यं ददाति च। वासुदेवस्य चिह्नानि दृष्ट्वा पापैः प्रमुच्यते। श्रीधरः सुकरे वामे हरिद्वर्णस्तु दृश्यते। वराहरूपिणं देवं कूर्माङ्गैरपि चिह्नितं गोपदं तत्र दृश्येत वाराहं वामनं तथा। पीतवर्णं तु देवानां रक्तवर्णं भयावहं नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितं। शङ्खचक्रगदाकूर्मः शङ्खो यत्र प्रदृश्यते शङ्खवर्णस्य देवानां वामे देवस्य लक्षणं। दामोदरं तथा स्थूलं मध्ये चक्रं प्रतिष्ठितं पूर्णद्वारेण संकीर्णा पीतरेखा च दृश्यते। छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः कपटे च महादुःखं शूलाग्रे तूरणं ध्रुवं ललाटे शेषभोगस्तु शिरोपरि सुकाञ्चनं। चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणं। वामपार्श्वे च वै चक्रे कृष्णवर्णस्तु पिङ्गलम्
लक्ष्मीनृसिंहदेवानां पृथग्वर्णस्तु दृश्यते लम्बोष्ठे च दरिद्रं स्यात् पिङ्गले हानिरेव च लग्नचक्रे भवेद्व्याधिर्विदारे मरणं ध्रुवं पादोदकं च निर्माल्यं मस्तके धारयेत् सदा विष्णोर्दृष्टं भक्षितव्यं तुलसीदलमिश्रितं कल्पकोटिसहस्राणि वैकुण्ठे वसति सदा शालिग्रामशिलाबिन्दुर्हत्याकोटिविनाशनः तस्मात् सम्पूजयेद्ध्यात्वा पूजितं चापि सर्वदा शालिग्रामशिलास्तोत्रं यः पठेच्च द्विजोत्तमः स गच्छेत् परमं स्थानं यत्र लोकेश्वरो हरिः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति दशावतारो देवानां पृथग्वर्णस्तु दृश्यते ईप्सितं लभते राज्यं विष्णुपूजामनुक्रमात् कोट्यो हि ब्रह्महत्यानाम् अगम्यागम्यकोटयः ताः सर्वा नाशमायान्ति विष्णोर्नैवेद्यभक्षणात् विष्णोः पादोदकं पीत्वा कोटिजन्माघनाशनं तस्मादष्टगुणं पापं भूमौ बिन्दुनिपातनात् अथ श्री दामोदराष्टकम् दामोदराय कृष्णाय करे वंशीधराय च उदरे दामबद्धाय बालकृष्णाय ते नमः ऊलूखलेन सम्बद्ध उदरेऽपि च बन्धनं मुक्तिदाता स्वयं बद्ध अन्यान् लोकान् विमुक्तये यमलार्जुनयोत्पाट्य नलकूवरमुक्तये मणिग्रीवाय मोक्षं च ददन्तं तं नमाम्यहं रिङ्गयं च समागच्छन् नङ्गणे यशोदाग्रतः पालायन परं देवं दामोदरं नमाम्यहम् ऊलूखलोपर्यारुह्य नवनीतं च भुञ्जयन् मर्कटान्नपि दत्तं तं बालकृष्णं नमाम्यहम् दधिभाण्डं खण्डयित्वा पलायित्वा गतोऽन्यतः नवनीतं चौरकं तं दामोदरं नमाम्यहम् दामोदरेति नामस्तु लोकान्मुक्तिप्रदायकं तेन तं संस्मरेन्नित्यं भवबन्धविमुक्तये यशोदायष्टिकां धृत्वा भीषयन्ती भयापहं भयभीताय कृष्णाय दामोदराय ते नमः दामोदराष्टकं नित्यं ये पठन्ति नरा भुवि ते भवबन्धनिर्मुक्ता यान्ति तं परमं पदम् श्रीनारायणार्पणमस्तु।